साधन पंचकम् वेदो नित्यमधीयतम् तदुदितम् कर्मास्वनुष्ठीयताम् तेनेशस्य विधीयताम् अवचितिम् कामे मते त्यज्यताम् पापोग परिधूयताम् भवसुखे दोषानुसंधीयताम् मात्मे इच्छा व्यवसीयताम् निजग्रहा तूर्णं विनिर्गम्यताम् संगा सस्व विधीयताम् भगवतो भक्तिं दृढां धीयताम् संत्यादि परिचीयताम् दृढतरम् कर्मासु संत्यज्यताम् सद्विद्वानुपसर्पताम् प्रतिदिनम् तत्पादुके सेव्यताम् ब्रह्मेकाक्षरमथ्यताम् श्रुतिशिरो वाक्यं समाकर्ण्यताम् वाक्यार्थश्च विचार्यताम् श्रुतिशिरा पक्ष समाश्रीयताम् दुस्तर्कासु विरम्यताम् श्रुतिमतस्तर्कोऽनुसन्धीयताम् ब्रह्मेव अस्मि विभाव्यता महरहर गर्व परित्यज्यताम् देहेऽहं व्रतिरुज्यताम् बुधजनैर्वाद परित्यक्तताम् क्षुद्रादिश्च चिकिष्यताम् प्रतिदिनम् भिक्षौषधम् भुज्यताम् स्वादन्नम् न तु याचताम् विधिवशा प्राप्ते न सन्तुष्यताम् शीतोष्णादि विषय्यता न तु वृथा वाक्यम् समूर्चायता मोदासीन्यमभिप्स्यताम् जनकृपा नैष्ठुर्यमुत्सृज्यताम् एकान्ते सुखमाश्यताम् भरतरे चेत समाधीयताम् पूर्णात्मा सुसमीक्षताम् जगदिदम् तदबाधितम् दृश्यताम् प्राकर्मा प्रविलाप्यताम् चित्तबलान् नप्युतरे शिल्ष्यताम् प्रारब्धम् तिह भुज्यतामथ पर ब्रह्मात्मना स्थीयताम् यश्लोकपञ्चकमिदम् पठते मनुष्य सञ्चिन्तयनिदनुशितन्तामुपेत्य तस्यासु संसृति दवानलतिव्रघोर ताप प्रशान्तिमुपयान्ति चित्ति प्रसादा श्रीमत्शङ्कराचार्य विरचितम् साधन पञ्चकम् सम्पूर्णम्।